श्रीकल्याणवृष्टिस्तवः कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मीस्वयंवरणमङ्गलदीपिकाभिः सेवाभि एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सा त्वद्विग्रहस्य परया सुधयाप्लुतस्य ईषत्वनामकलुषाः कतिवा न सन्ति ब्रह्मादयः प्रतिभवम् प्रलयाभिभूताः एकस्य योस्तव सकृप्रणतिं करोति लब्ध्वा सकृत्रिपुरसुन्दरितावकीनम् कारुण्यकन्दलितकान्तिभरङ्कटाक्षम् कन्दर्पको सम्मोहयन्ति तरुणेर्भुवनत्रयेपि ह्रीङ्कारमेव तव नाम गृणन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्संसृतोऽयमभटा नन्दनवने स हलोकपालै हन्तुः पुरामधिगलम् परिपीयमानः क्रूरः कथं न भवितागरलस्य वेगः नाश्वासनाय यदि मा दे देहस्य शश्वतमृता प्लुतशीतलस्य सर्वज्ञतां सदसि वाक् पटुतां प्रसूते देवी त्वदङ्घ्रिसरसीरुहयोः प्रणा किञ्च स्फुरन्मपुटमुज्ज्वलमातृपत्रम् द्वे चामरे च महतीं ददाति कारुण्यवारिधिभिरम्बभवात् पटाक्षैः आलोकयत्रिपुरसङ्गरिमामनाथम् त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णम् न्तेतरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैव तेषु त्वामेव देवि मनसा समनोस्मरामि त्वामेव नौमि शरणं जननि लक्षेषु सत्स्वकटाक्षनिरीक्षणाना आलोकयत्रिपुरसुन्दरि मां कदाचित् नूनं मया तु सदृशः करुणैकपात्रम् जातो जनिष्यति जनो न च जायते वा ह्रीं श्रीमिति प्रतिदिनं जपतान्तवाख्या किं नामदुर्लभमिह त्रिपुराधिवासे माला तान् सेवते वसुमती स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षी त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं ोपसंहृतिषु कल्पितताण्डवस्य देवस्य खण्डपरशोः परभैरवस्य पर पाशाङ्कुशैक्षवशरासनपुष्पवाणा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदन्तवार्धम् तेजः परं बहुलकुङ्कुमपङ्कशोणम् भास्वत्किरीटममृतांशुकलावतं मध्ये त्रिकोणनिलयं परमामृतार्द्रम् ्रीङ्कारमेव तव नाम तदेवरूपं त्वन्नाम त्रिपुरे गृणन्ति त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसं भवादे ह्रीङ्कारत्रय महता मन्त्रेण सन्दीपितम् स्तोत्रं यः प्रतिवा सरन्तव पुरो मातर्जपेन्मन्त्रवित् तस्य क्षोणि भुजो भवन्ति वशदा लक्ष्मीश्चिरस्तायिनी वाणी निर्मलसूक्तिभारभरित जागर्तिधीर्घं वयः वाणी निर्मलसूक्तिभारभरित जागर्तिधीर्घं वयः इति श्रीशङ्करभगवत्पूज्यपादविरचितः कल्याणवृष्टिस्तवः